ఓం పఠామి సంస్కృతం నిత్యం వదామి సంస్కృతం సదా ధ్యాయామి సంస్కృతం సమ్యక్ వందే సంస్కృతమాతరం సంస్కృతస్య ప్రసారాయ నైజం సర్వం దదామ్యహం సంస్కృతస్య సదా భక్తో వందే సంస్కృతమాతరం సంస్కృతస్య కృతే జీవన్ సంస్కృతస్య కృతే యజన్ ఆత్మానమాహుతం మన్యే వందే సంస్కృతమాతరం హిందూధర్మం సమాజం చ పవిత్రాం సంస్కృతిం తథా సంరక్ష్య నను కుర్యామ విశ్వం శాంతి సమన్వితం. नमो नमः। मम नाम रञ्जनी। अहं फ्रीमाण्ट् संस्कृतकेन्द्रस्य कार्यकर्त्री अस्मि। विवेकानन्दस्वामिनः जयन्तीम् उद्दिश्य आयोजिते अद्यतनविशेषभाषणकार्यक्रमे भवतां सर्वेषां हार्दं स्वागतमस्ति। आदौ स्वामिनः कीर्तिं स्मारयितुं केनडादेशे वान्कूवर् नगरे वसन्तीं शाम्भवी भगिनीम् एकं गीतं गातुम् आह्वयामि। नमस्ते भगिनी। नमस्ते। मूर्तमहेश्वरम् उज्ज्वलभास्करम् इष्टममरनरवन्द्यम्। मूर्तमहेश्वरम् उज्ज्वलभास्करम् इष्टममरनरवन्द्यम्। वन्दे वेदतनुमूर्जितगर्हित काञ्चनकामिनिबन्धम्। वन्दे वेदतनुमूर्जितगर्हित काञ्चनकामिनिबन्धम्। मूर्तमहेश्वरम् उज्ज्वलभास्करम् इष्टममरनरवन्द्यम्। कोटिभानुकरदीप्तसिंहमहो कटितटकौपीनवन्तम्। कोटिभानुकरदीप्तसिंहमहो कटितटकौपीनवन्तम्। अभिरभिहुङ्कारनादितदिन्मुख अभिरभिहुङ्कारनादितदिन्मुख प्रचण्डताण्डवनृत्यम्। अभिरभिहुङ्कारनादितदिन्मुख प्रचण्डताण्डवनृत्यम्। मूर्तमहेश्वरम् उज्ज्वलभास्करम् इष्टममरनरवन्द्यम्। भुक्तिमुक्तिकृपाकटाक्षप्रेक्षणम् अघदलविदलनदक्षम्। भुक्तिमुक्तिकृपाकटाक्षप्रेक्षणम् अघदलविदलनदक्षम्। बालचन्द्रधरमिन्दुवन्द्यमिह बालचन्द्रधरमिन्दुवन्द्यमिह नौमि गुरुविवेकानन्दम्। बालचन्द्रधरमिन्दुवन्द्यमिह नौमि गुरुविवेकानन्दम्। मूर्तमहेश्वरम् उज्ज्वलभास्करम् इष्टममरनरवन्द्यम्। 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 धन्यवादः भगिनी।
अग्रे अद्यतनभाषणस्य वक्तुः परिचयं कारयितुं मौण्टन् हौस् संस्कृतकेन्द्रस्य कार्यकर्तारं विजयमहोदयं निवेदयामि। नमस्ते महोदय। नमस्ते। अस्माकं सौभाग्यं यत् अद्य अस्मान् प्रेरयितुं श्री गणेश शिवराम महोदयः अत्र समागतः अस्ति। तस्य लघुपरिचयम् अहम् अधुना कारयामि। गणेश महोदयः टेनिसी राज्ये नॉक्सविल् नगरे वसति। तत्रत्य संस्कृतकेन्द्रस्य संयोजकः अस्ति। अयं महोदयः पिन्ड्राप् सेक्यूरिटी इति संस्थायां प्रगतवैज्ञानिकः भूत्वा कार्यं करोति। पूर्वं सः यूनिवर्सिटी ऑफ मेरीलैंड विश्वविद्यालये स्नातकोत्तरपदवीं विद्यावारिधिपदवीं च समापितवान्। तत्रैव संस्कृतभारत्याः चालिते सम्भाषणशिबिरे महोदयस्य संस्कृत अध्ययनम् आरब्धम् आसीत्। 2018 तः आरभ्य अट्लाण्टा संस्कृतकेन्द्रे कार्यकर्ता भूत्वा महोदयस्य अध्ययनम् अध्यापनं च अभवत्। सः सम्प्रति संस्कृतभारत्याः युवविभागे कैम्पस् संस्कृतं नेट्वर्क् इत्यस्य प्रकल्पस्य अपि दायित्वं वहति। भारतीयविज्ञाने अस्य महोदयस्य महती अभिरुचिः वर्तते। अस्मिन्नेव विषये बालानां यूनाम् अध्यापने इतोपि कार्यं साधयितुम् इच्छति। स्वागतं महोदय। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नमो नमः। जनवरी मासस्य 12 दिनाङ्के युवादिनम् आचर्यते। स्वामी विवेकानन्दस्य 62अधिक-100तमं जन्मदिनम्। अद्य युवादिनस्य आचरणार्थम् अयं भाषणकार्यक्रमः। स्वामी विवेकानन्दः आबाल्यात् प्रतिभावान् छात्रः, दीनजनानां कृते परमदयालुः, स्वयं मुमुक्षुः च। युवावस्थायां ब्रह्मचर्याश्रमे एव रामकृष्णपरमहंसम् अधिगम्य किं भवान् ईश्वरं दृष्टवान् इति प्रश्नं कृतवान्। युवावस्थायाम् एव ईश्वरं द्रष्टुम् इच्छा विवेकानन्दे कुतः आयात्? किञ्चित् चिन्तयामः। पराधीने देशे दुःखं दैन्यं सर्वत्र आसीत्। तद् दृष्ट्वा अनुकम्पया दुःखनिवृत्तिम् आनन्दं च प्राप्तुम् अन्येभ्यः अपि प्रापयितुम् इच्छया ईश्वरदिदृक्षा जागृता स्यात्। जिज्ञासुः विवेकानन्दः तत्त्वदर्शिनं ज्ञानिनं रामकृष्णपरमहंसं प्रणिपत्य शिष्यः सन् परिप्रश्नेन सेवया च ज्ञानं ईश्वर साक्षात्कारं च प्राप्तवान्। प्रायः सः अजानत् यत् सार्धशतवर्षेभ्यः अनन्तरं भारतीयाः अमेरिकादेशस्य समाजे विभिन्नेषु क्षेत्रेषु अग्रणयः भविष्यन्ति इति। अतः एव सः भगीरथप्रयत्नेन सनातनधर्मस्य वेदान्तविचारस्य च अमृतम् अमेरिकादेशे प्रचारयितुम् आगतवान्। तदा अत्र किमपि मन्दिरं न आसीत्। पटेल् ब्रदर्स् वा भारतीयभोजनालयाः वा न आसन्। क्रैस्तवमतस्य उग्रवादिनां तिरस्कारं द्वेषं च सहित्वा, प्राणघातकं शैत्यं सहित्वा च अमेरिकादेशस्य मुख्यनगरेषु भाषणानि कृतवान्। वयं सर्वे धन्याः यत् स्वामी विवेकानन्दः अस्माकम् आगमनात् प्रागेव अस्मिन् देशे अस्मद्धर्मस्य विचारान् सुस्पष्टं बोधितवान्।
स्वामी विवेकानन्देन वपितस्य धर्मबीजस्य फलानि एव अद्य वयं भारतीयाः अस्मिन् देशे धनकीर्तियशोभिः अनुभवामः। मम भाषणस्य मुख्यविषयः युवानन्दः इति अस्ति। एतावत् अहं स्वामी विवेकानन्दस्य विषये उक्तवान्। युवानन्दः कः इति सर्वेषां जिज्ञासा स्यात्। यूनाम् आनन्दः युवानन्दः। यदा अहं 17 वयस्कः आसं तदा मत्पितरौ मां पितृश्वसेयाभ्यां सह किञ्चन युवाशिबिरं प्रेषितवन्तौ। शिबिरे मम तावती आसक्तिः न आसीत्। भ्रातृभ्यः सह जल्पने क्रीडया समयः यापितः। तथापि शिबिरस्य सत्सङ्गे स्वामिन्याः विमलानन्दायाः भाषणं मम बहु अरोचत। यद्यपि सम्पूर्णं भाषणं न स्मरामि तथापि तस्याः भाषणेन प्रेरितः सन् किञ्चित् अद्य वदामि। तैत्तिरीयोपनिषदि ब्रह्मानन्दवल्यां किञ्चन वाक्यं वर्तते। युवा स्यात् साधु युवाध्यायकः आशिष्ठो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः इति। एकस्य मनुष्यस्य आनन्दस्य परिमाणत्वेन उत्तमगुणयुक्तस्य कस्यचित् यूनः गुणविशेषाः अत्र सूचिताः। युवा आनन्दं प्राप्तुं कीदृशः स्यात्, कान् गुणान् च अर्जयेत् इति अस्मिन् वाक्ये उक्तम्। युवा साधुः, अध्यायकः, आशिष्ठः, दृढिष्ठः, बलिष्ठः च भवेत्। तस्य कृते इयं पृथिवी सर्वा अपि वित्तेन उपभोगसाधनेन पूर्णा स्यात्। तादृशस्य युवकस्य आनन्दः एव मनुष्यस्य आनन्दस्य परिमाणः। अस्य वाक्यस्य प्रतिपदम् अवलोक्य वयं कथम् अस्मज्जीवनम् आनन्दमयं कुर्मः इति किञ्चित् चिन्तयामः। युवा साधुः स्यात्। साधुः इति पदस्य शब्दकोशे अर्थम् अन्विषामः चेत् धर्मादिकार्यं साध्यति इति साधुः इति शब्दकल्पद्रुमे दृश्यते। भगवद्गीतायां श्रीकृष्णः वदति, अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः। यः कोऽपि सदाचारहीनः सन् अपि माम् अनन्यभावेन भजते सः साधुः एव मन्तव्यः इति कृष्णः वदति। अतः वयं सर्वे युवानः प्रथमं भक्तियोगे श्रीकृष्णेन उक्तान् भक्तगुणान् सम्पाद्य सत्त्वगुणसम्पन्नाः साधुयुवानः भवामः। द्वितीयः गुणः अध्यायकः इति। भाष्यकारः आदिशङ्कराचार्यः अध्यायकः इत्यस्य अधीतवेदः इति अर्थं करोति। धर्मः कः अधर्मः कः इति ज्ञातुं गुरुसम्मुखे वेदानाम् अध्ययनं करणीयम्। किन्तु इदानीन्तने अधिकतया वयं पाठशालाः गत्वा 12 वर्षाणि पठित्वा महाविद्यालयात् स्नातकपदवीः प्राप्नुमः। किं पाठशालासु 16 वर्षाणां पठनम् अध्ययनम् इति न परिगण्यते? अस्य समाधानार्थं विष्णुपुराणे अयं श्लोकः वर्तते।
तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाय परं कर्म विद्यान्या शिल्पनैपुणम्। अस्य सुभाषितस्य तात्पर्यम् एवम् अस्ति। यत् अस्मान् पुण्यपापादिना न बध्नाति तत् कर्म, सा विद्या या मुक्तिं ददाति, अस्मान् बन्धनात् मोचयति च, अन्यकर्माणि श्रान्तिं जनयन्ति। अन्याः विद्याः सर्वाः अपि शिल्पनैपुणानि इत्युक्ते क्रियाकौशलानि इति परिगण्यन्ते। तर्हि वयं पाठशालासु महाविद्यालयेषु यत्किमपि पठामः तत्सर्वं कार्यनिर्वहणस्य कुशलतां प्राप्तुम् एव। पठनं समाप्य वयं सर्वे उद्योगं कुर्मः। अधीतानां गणितादिविषयाणां ज्ञानेन उद्योगं प्राप्नुमः। किमर्थम् उद्योगः? उद्योगः धनं सम्पादयितुं। धनं किमर्थम्? उदरभरणार्थं, कामनापूर्त्यर्थं च। अधिकेन श्रमेण अधिकं धनं सम्पाद्य उत्तमवस्त्राणि, उत्तमगृहम्, उत्तमभोजनानि च प्राप्नुमः। यदि सदा सर्वकालम् अपि उद्योगे धनार्जने एव रताः भवेम तर्हि किं वयं बन्धनात् मोचनं प्राप्नुमः? उत इतोपि जटिलेषु बन्धनेषु पतामः? चिन्तयामः भोः, मुक्तिः इत्युक्ते किं? का सा विद्या यया मुक्तिः भवति? अस्माभिः अवश्यं चिन्तनीयाः विषयाः। संस्कृतपठनेन किञ्चित् वा शास्त्राध्ययनेन सा विद्या प्राप्तुं शक्या। धर्मं ज्ञातुं वेदाध्ययनम् एकमात्रं मार्गः न। अस्माकं संस्कृतसाहित्ये अनेकानि काव्यनाटकानि, पुराणानि च सन्ति, यानि कान्तासम्मिततया मित्रवत् सरलतया धर्मं बोधयन्ति। कः धर्मः? का मुक्तिः? का विद्या? कः ईश्वरः? इत्येतेषां प्रश्नानां समाधानं संस्कृताध्ययनेन, वाङ्मयपरिचयेन च वयं प्राप्तुं शक्नुमः। अतः विलम्बः मास्तु। आयान्तु सर्वे अपि स्वस्वविश्वविद्यालयेषु क्याम्पस् संस्कृतगणं रचयामः। मिलित्वा संस्कृतं, संस्कृतसाहित्यं च पठामः। शिल्पनैपुणेन सह विद्यामपि अर्जयामः। अग्रिमः गुणः आशिष्ठः इति। आशिष्ठः इत्युक्ते सम्यक् अनुशासनयुक्तः, क्षिप्रकार्यः इति। अनुशासनं तु यूनां कृते अतीव महत्वपूर्णम्। अनुशासनेन विना इन्द्रियनिग्रहं, चरित्रनिर्माणं च दुष्करं भवति। युवभिः मुख्यतया दुर्व्यसनानि त्यक्तव्यानि। अद्यत्वे मद्यपानादि उन्मादजन्यान् पदार्थान् अधिकतमयुवानः त्यजन्ति इति सन्तोषाय प्रतिदिनं नियमितरीत्या व्यायामेन, ध्यानेन, पूजया च अनुशासनं भवति। इदानीन्तने एटॉमिक हैबिट्स, डीप वर्क इत्यादयः शब्दाः सर्वेषां जिह्वाग्रे सन्ति। एते सर्वे अपि आधुनिक ट्रेंडिंग विषयाः अनुशासनम् एव बोधयन्ति। अष्टाङ्गयोगे प्रतिपादिताः यमनियमाः, आसनं, प्राणायामः च अस्मान् सम्यक् अनुशिष्टाः कर्तुम् उपकुर्वन्ति। अतः योगशास्त्रपठनेन, तस्य आचरणेन च वयम् आशिष्टाः युवानः भवामः। युवा
दृढिष्ठः स्यात्। दृढता मनसः विचाराणां च भवेत्। इदानीन्तने सर्वत्र यूनां मनक्लेशाः वर्धन्ते। अभ्यासस्य भारः, उद्योगस्य आयासः, मातापितॄणाम् अतृप्याः आकाङ्क्षाः च यूनाम् उद्वेगं जनयन्ति। एवं सति कथं वयं दृढाः भवेम? पुनः अस्य कृते अस्माकं शास्त्रेषु नैके उपायाः सूचिताः। ध्यानं, नित्यपूजा इत्यादयः अस्माकं मनः दृढीकुर्वन्ति। सत्सङ्गः, सामूहिकपारायणानि च अस्मान् मनक्लेशेभ्यः निवारयन्ति। संस्कृतभारत्यां प्रतिमासं गीतवर्गः भवति। संस्कृत भाषायां सङ्गीतं पठित्वा, सङ्गीतं गीत्वा च मनसः पीडनं वयं न्यूनीकर्तुं शक्नुमः। प्रतिशुक्ल एकादशी भगवद्गीतायाः पारायणं भवति। एतेषु वर्गेषु भवन्तः स्वं योजयित्वा सत्सङ्गस्य आनन्दं प्राप्तुं शक्नुवन्ति। आदिशङ्कराचार्यैः विरचिते सुब्रह्मण्यभुजङ्गे अपि मनक्लेशं निवारयितुं श्लोकाः वर्तन्ते। छन्दोबद्धश्लोकानां सुष्ठु उच्चारणेन मनः शान्तः भवति। अतः मनसः दृढतायै अपि संस्कृतपठनम् उपकरोति। मानसिकदृढतां संरक्ष्य वैचारिकदृढता अपि अस्माभिः वर्धनीया। अस्मिन् लोके हिन्दुमतस्य विरोधिनः वर्धमानाः सन्ति। पाठशालासु, विश्वविद्यालयेषु च अस्माकं संस्कृतेः तिरस्कारं कुर्वन्ति। पाठ्यपुस्तकेषु हिन्दुमतस्य निन्दां कुर्वन्ति। अहं श्रुतवान् यत् अस्मदीयाः छात्राः तिरस्कारभयेन भोजनपेटिकासु भारतीयभोजनम् अपि नेतुं सङ्कोचं कुर्वन्ति इति। समाजे अपि पश्यामः, एकत्र भारतीयमूलस्य गोपनेन राजनैतिकवृद्धिः भवति, अपरत्र विवेकबुद्धियुक्तानां सनातनधर्मिणां तिरस्कारः एव भवति। एवं स्थितौ अस्मद्यूनां हीनभावः वर्धेत, आत्मविश्वासः अपि क्षीयेत्। तन्निवारयितुम् अस्मत् समाजस्य ज्येष्ठैः यूनां सम्भ्रमनिवारणाय विशेषकार्यक्रमाः आयोजनीयाः। भोः मित्राणि, कदापि आत्मानं न अवसादयन्तु। श्रीकृष्णः गीतायां वदति किल, उद्धरेदात्मनात्मानं नात्मानमवसादयेत्, आत्मैव ह्यात्मनो बन्धुः, आत्मैव रिपुरात्मनः। वयं सर्वे स्वप्रयत्नेन अस्माकं आत्मविश्वासं वर्धयेम। धर्मो रक्षति रक्षितः। धन मान यशादीनां लोभेन कदापि अस्मद्धर्मं न त्यजामः। संस्कृतपठनेन, शास्त्रपरिचयेन च स्वयंबोधं, शत्रुबोधं च प्राप्य वैचारिकदृढतां वर्धयामः। युवा बलिष्ठः भवेत्। बलं मानसिकं, शारीरिकं, सामाजिकं च भवेत्। मानसिकबलस्य विषये अहं पूर्वमेव उक्तवान्। शारीरिकबलं वर्धयितुं युवानः व्यायामशालां गत्वा व्यायामं कुर्वन्ति। विभिन्नासु शारीरिकक्रीडासु रमन्ते च। सूर्यनमस्कारादीनि योगासनानि अपि शरीरबलं वर्धयन्ति, स्वास्थ्यं रक्षन्ति च। अस्मद्युवानः योगशास्त्रस्य, हठयोगग्रन्थस्य च अभ्यासं कृत्वा सुष्ठु सांस्कृतिकमूलैः सह अन्यान् पाठयितुं शक्नुवन्ति। इदानीन्तने विशेषतया पाश्चात्यदेशेषु
आधुनिक वैद्यकीयविज्ञाने विश्वासः क्षीयमाणः वर्तते। अयम् उचितः समयः यत् वयं संस्कृतज्ञाः आयुर्वेदस्य अपि अध्ययनं कृत्वा रोगनिवारणस्य मार्गान् दर्शयितुं शक्नुमः। ओषधिवनस्पतीनां सजीवकृषिः, गोमूत्र गोमयादीनां प्रयोगः च वयं पुनः उज्जीव्य विश्वकल्याणं साधयितुं शक्नुमः। सर्वत्र सनातनधर्मिणां सामाजिकबलं समाजस्य अन्यसमूहानाम् अपेक्षया शिथिलम् एव। वयं युवानः अत्र विशेषम् अवधानं दत्त्वा स्वस्वविश्वविद्यालयेषु मैत्रीभावं सङ्घटनशक्तिं च वर्धयामः। तदर्थं स्वर्णावकाशः यत् अस्मिन् वर्षे आगस्ट् मासस्य 8 दिनाङ्कात् 10 दिनाङ्कपर्यन्तं कैम्प धीमहि नाम्नः युवासम्मेलनं शिकागो नगरे भविष्यति। एतत् सम्मेलनं संस्कृतभारत्या आयोजितम् अस्ति। अधिकाधिकं युवानः कृपया पञ्जीकुर्वन्तु। सम्मेलनम् आगत्य परस्परमैत्रीं सामाजिकबलं च वर्धयन्तु। सर्वान् कार्यकर्तॄन् प्रार्थयामि भवतां युवासन्ततिः युवासम्मेलनार्थम् आगन्तुं प्रेरयन्तु। वयं सर्वे सामाजिकबलस्य वर्धनाय परिश्रमं कुर्मः। अन्ततो गत्वा आनन्दार्थं यूनः कृते इयं सर्वा पृथिवी धनेन पूर्णा भवेत् इति उपनिषद्वाक्यं वदति। सर्वे अपि युवानः चक्रवर्तिनः अथवा मल्टीबिलियनर्स् वा भवितुं न शक्नुवन्ति। अस्य वाक्यस्य एवं तात्पर्यं स्वीकर्तुं शक्नुमः। साधु युवानः स्वसामर्थ्येन पृथिव्यां यत्र कुत्र अपि गच्छन्ति प्रयत्नेन तत्र वित्तस्य निर्माणं कर्तुं शक्नुवन्ति इति। इदानीन्तने सहारा मरुभूमिषु अपि सूर्यप्रकाशेन विद्युत् उत्पादयितुं महातन्त्राणि रच्यमानाः सन्ति। अतः बुद्धेः प्रयोगेण सर्वत्र वित्तं प्राप्तुं शक्यते। भोः मित्राणि, महाविद्यालयेषु अध्ययनं समाप्य काचित् महासंस्था एव मह्यम् उद्योगं दद्यात्, तेन एव जीवनस्य उद्धरणं भवेत् इति मा चिन्तयन्तु। स्वयं स्वक्षेत्रे एव परिश्रमेण स्वायत्ततया वित्तनिर्माणं कर्तुं वयं समर्थाः। उद्योगिनं पुरुषसिंहमुपैति लक्ष्मीः इति अस्माकं सूक्तिः वर्तते। स्वायत्ततया स्वबुद्ध्या स्वपरिश्रमेण अस्माकं कृते इयं सर्वा अपि पृथिवी वित्तेन पूर्णा भविष्यति। अस्मिन् सुदिने वयं सर्वे प्रतिज्ञां कुर्मः यत् वयं साधुयुवानः भवामः, आशिष्ठाः भवामः, दृढिष्ठाः भवामः, बलिष्ठाः भवामः, उद्योगिनः सन्तः सर्वत्र वित्तनिर्माणं कुर्मः, वयम् आनन्दाः भवामः। युवा स्यात् साधु युवाध्यायकः, आशिष्ठो दृढिष्ठो बलिष्ठः, तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात्, स एको मानुष आनन्दः। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। नमस्ते।
अन्ते धन्यवादसमर्पणार्थं सान् रमोन् संस्कृतकेन्द्रस्य कार्यकर्त्रीं वसुधा भगिनीम् आह्वयामि। नमस्ते भगिनी। नमस्ते। यूनां गुणलक्षणानि कानि भवेयुः, तेषाम् आनन्दस्य मूलं किम् इति उत्तमरीत्या सप्रमाणं गणेशमहोदयः उपस्थापितवान् अद्य। न केवलं यूनाम् अपि तु सर्वेषां कृते भाषणमिदं प्रेरणादायकं स्यात् इति आशास्महे वयं। महोदयाय हार्दं कृतज्ञं निवेदयामि। अस्मिन् कार्यक्रमे भागम् ऊढवभ्यः सर्वेभ्यः कार्यकर्तृभ्यः अपि धन्यवादान् समर्पयामि। अधुना अहं शान्तिमन्त्रेण इमं कार्यक्रमं समाप्तिं नयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।